श्रीगुरुभ्यो नमः ओं तत्सत् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कविनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणाङ्ग्रह्मणस्पथ आनः शृन्नन् नोति विस्सीदसादनं श्रीमहागणपतये नमः एकदन्तं महाकायं लम्बोदरं गजाननं विघ्नविनाशकं देवं हिरम्भं प्रणमम्यहम् ओ गुरुदेवाय विद्महे श्रीचैतन्यरूपाय धीमहि तन्नो गुरुप्रचोदया गुरुर्ब्रह्मा गुरुर्विष्णुगुरुर्देवमहेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः मन्नथः श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः ओ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमुस्तुते शक्तिभूते सनातने। गुणाश्रये गुणमये नारायणि नमोस्तु ते सर्वस्यार्ति सर्वस्यार्तिहरे देवि नारायणि नमस्तुते। अथ ललितापञ्चकम् प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलीपल्लवाढ्यां माणिक्य हेमवलयाङ्गदशोभमाना पुण्रेक्षुचापकुसुमेषु श्रीनिदधानां प्रातर्नमामि ललिताचरनारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः सुवेपरशिवं ललितां भवानी त्रय्यन्तवेद्यविभवां करुणानवत्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरिं निगमवाङ्मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्री भवीतीजगता जननी परेती बागदेवते वचसात्रिपुरेश्वरी यहाँ श्लोकपंचकम ललितांबिका यहा सौभाग्यदं सूललितं पठति प्रभाते तस्म दधाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमल सौख्यमनंत इति श्रीमत् शंकराचार्य कृतं ललिता पंचकं ओम तत्सत् यदक्षरं परिभ्रष्टं मात्रहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात्महेश्वरि ॐ